ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणा कृष्ण पुनर्योगं च संशसि यश्रेययेतयोरेहम् तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निध्वन्त्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवतन्ति न पण्डिताः एकमभ्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत्साङ्ख्यैः प्राप्यते यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यंश्च योगञ्च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मजितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिभ्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् कश्चन स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषत् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति तारयन्। ब्रह्मण्याताय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविमापसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वन्न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नातत्ते कस्यचित् पापं न चैव कृतौ विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यति जन्तवः। ज्ञानेन तुदज्ञानं येषां
येषान्नाश्चितमात्मनः तेषामादित्य वैज्ञानं प्रकाशयति तत्परं तद्बुद्धस्य तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृद्धिं ज्ञानि निर्धूतकल्मषाः विद्या विनय संपन्ने ब्रह्मणे कवि हस्तिनी सुनिश्चैव पाहे च पंडिता समदर्शिनः इहैव तर्जित सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रकृष् येत् प्रियं प्राप्य नोद्विजेन् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगाः दुःखयोनयवेव ते आत्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यश्चोढुं प्राक्शरीर विमोक्षणात् कामक्रोधोद्भववेहं स युक्तः स सुखी नरः योऽन्तसुखोऽन्तराराम तदान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽति गच्छति लभन्ते ब्रह्मनिर्वाणम् ऋष्यः क्षीणकल्मषाः चिन्नद्वैता यदात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुषैवान्तरे प्रवोः चक्षुषैवान्तरप्रवोः प्राणपानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विहते चाभयक्रोधः यः सथा मुक्त एव सः भोक्तारैर्यज्ञतपसां सर्वलोकमहेश्वरं स्कृतं सर्वभूतानां ज्ञात्वा मां शान्तिं ऋच्छति
ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। पंचमोऽध्यायः पंचमोऽध्यायः। श्री भगवान् श्रीभगवानुवाच श्रीभगवानुवाच पंचमोऽध्यायः। and second shloka, third pada. तयोस्तु कर्म संन्यासात् 19th shloka, first pada. इहैव तैर्जित सर्गः Taijita sargaha. There one visarga is there, Bhagini. So taijita sargaha. इहैव तैर्जित सर्गः। द्वित्वम् Fifth shloka, third pada. एकं सांख्यं च योगं च। Fifth shloka. Third padam. Yes. एकं सांख्यं च योगं च। सांख्यं च योगं च. सांख्यं च योगं च। Repeat, Bhagini. एकं सांख्यं च एकम. Okay. एकं सांख्यं च योगं च। Seventh shloka, second pada. Seventh sloka, second pada. विजितात्मा जितेन्द्रियः। विजितात्मा. No dirgha. Not viji. Vijitatma. विजितात्मा जितेन्द्रियः। Both the tas are dirgha there. Vijitatma jitendriyah. विजितात्मा Not viji. Vijitatma. विजितात्मा जितेन्द्रियः। 14th shloka, first pada. न कर्तृत्वं. न कर्तृत्वं न कर्माणि। 15th shloka, fourth pada. तेन मुह्यन्ति जन्तवः। 16th shloka, first pada. ज्ञानेन तुतज्ञानं ज्ञानेन तु तदज्ञानं. ज्ञानेन तु तदज्ञानं. ज्ञानेन तु तदज्ञानं। Not tadang. तदज्ञानं. तदज्ञानं. Practice Bhagini. 17th shloka, first pada. तद्बुद्धस्य तथा। There one ya is there, you are missing that. Tadbuddha yastadatmanah. Ya is there. Tadbuddha yas. Okay. Tadbuddhayastadatmanah. Tadatmanah. Okay. Fourth pada. 17th fourth pada. Jnana nirdhut kalmashaha. Jnana nirdhuta kalmashaha. Jnana nirdhuta kalmashaha. 18th shloka, second pada. Brahmane dirgha. Brahmane kavi hastini. Brahmane kavi hastini. Third pada.
शुनिश्चैव स्वबाहे च शुनिश्चैव Bhagini, there is no Shunish. Shuni Chaivash Swapakecha. After Chaivash, one Dvitum is there. Shuni Chaivash Swapakecha. सुनिश्चैव स्वबाहेश्च Not Kesha, Kecha. Kecha. बाहेश्च Hmm. बाहे 19th shloka, first pada. इहैव तर्जितः सर्गः तैर्जितः सर्गः. तैर्जितः सर्गः इहैव तैर्जितः सर्गः 20th shloka, first pada. न प्रकृष्येत् प्रियं प्राप्य न प्रहृष्येत् प्रियं प्राप्य. न प्रकृष्येत् there one Dvitum Bhagini. न प्रकृष्येत् प्रियं प्राप्य connecting is easy for that. न प्रकृष्येत् प्रियं प्राप्य. Second pada. नोद्विजेन् प्राप्य चाप्रियम्. Third pada. स्थिरबुद्धिरसम्मूढः Continue. ब्रह्मविद् ब्रह्मणि स्थितः. ब्रह्मणि स्थितः. There one Dvitum Bhagini. ब्रह्मणि स्थितः. स्थितः. There Mahaprana also. स्थितः. ब्रह्मणि स्थितः. ब्रह्मणि स्थितः. 24th first pada. योऽन्तः सुखोऽन्तरारामः. योऽन्तः सुखो Mahaprana. योऽन्तः there one Dvitum. योऽन्तः सुखोऽन्तरारामः. योऽन्तः सुखोऽन्तरारामः. सुखोऽन्तरा. सुखोऽन्तरारामः. Second pada. योऽन्तः सुखोऽन्तरारामः. Continue Bhagini. Second pada. तथान्तर्ज्योतिरेव यः. तथान्तर्ज्योतिरेव यः. तथान्तर्ज्योतिरेव यः. 27th shloka, second pada. चक्षुश्चैवान्तरे भ्रुवोः. चक्षुष there one Dvitum. चक्षुश्चैवान्तरे भ्रुवोः. Mahaprana. चक्षुश्चैवान्तरे भ्रुवोः. 27th third pada. प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ. नासाभ्यन्तरचारिणौ. 29th third pada. सुकृतं सर्वभूतानां. Bhutanam Mahaprana. That is. And fourth pada. सर्वभूतानां ज्ञात्वा मां शान्तिं मृच्छति. मृच्छति. Okay, Bhagini. Dhanyavadah, Bhagini. Little practice, little more. Okay. Thank you, madam. Devika Bhagini. Start pannalam Bhagini. Yes. ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण
पुनर्योगं च संससि यच्छ्रेय एतयोरेकं तन्मे भृगि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासः कर्मयोगच्छ निःश्रेयसकरावुभौ तयोस्ते कर्म सन्न्यासात् कर्मयोगो विशिष्यते न्यायश्च नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निद्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उपयो विन्दते फलम् यत्संख्य प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्ति महाबाहो दुःखमाप्तिमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगं युक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् पुंसन् जिघ्रन् असनन् गच्छन् श्वसन् प्रलभन् उत्सृजन् गृह्णन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्यदाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन भद्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि यो हि न कर्म कुर्वन्ति सङ्गं त्यक्त्वात्म शुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैतिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखौ वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तुत्वन्न कर्माणि लोकस्य सुकृजति प्रभुः न कर्मफल संयोगं स्वभावस्तु पर्वते नातते कस्यचित् पापं न चैव सुकृतौ विभुः आज्ञानेनावृतं ज्ञानं तेन मुक्त्यन्ति जन्तव ज्ञानेन दुत्तज्ञानं येषां नासीदमात्मनः देशामादित्यवज्ञानं प्रकाशयति तत्परं तत्पृथयस्ततात्मानः तन्निष्ठा तत्परायणः कञ्चन्त्य पुनरावृत्तिं ज्ञानानितुत कल्मषाः विद्या विनय संपन्ने ब्रह्मणे कविहस्तिनि शुनिशैव स्वपाके च पंडिता समदर्शिनः इहैव दर्जितः सर्गः येषां साम्ये स्थितं मनः निर्दोषां हि सम्भ्रमः तस्मात् ब्राह्मणी ते स्थिताः न ब्रह्मृत्येत् प्रियं प्राप्य
नो विजेत्राप्य शाप्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्राह्मणि स्थितः वाक्यस्पर्शेष्व सक्तात्मा विदत्यात्मनि यत् सुखम् सब्रह्मयोगयुक्तात्मा सुखमक्षयमाप्नुते ये हि संपर्च संपर्शजा योगः भोगः दुःखयो नय एव ते आत्यन्वत्त कौन्तेय न तेषु रमते पुतः शक्नोति यः सोढुं प्राक् शरीरविमोक्षणात् कामक्रोधोद्भवत्वेहं संयुक्तः स सुखी नरक योऽन्तः सुखोऽन्तरा रामः तथान्तर्ज्योतिरेव याः संयोगी ब्रह्मभूतोऽधिगच्छति लपन्ते ब्रह्मनिर्वाणं ऋष्यक्षीणकल्मषाः सिन्नद्वैत यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनायते चेतसाम् अपीतो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् पश्यन् ध्रुवा बहिर्बाह्यात् सख्युत्सुसैवातरे भ्रुवोः प्राणापानौ समौ कृत्वा न साभ्यन्तरशारिणौ यदेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छा भयात् क्रोधः यस्यदा मुक्त एव सः भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोः नाम पंचमोऽध्यायः। कृष्णार्पणम्। श्री भगवानुवाच भग भग अधितमं प्राक्टिस् भग practice पण्णि भगवत् भगवान् भगवान् उवाच भग practice you more you practice that Bhagavan Srimad Bhagavat that also Bhagavad Gita su Srimad Bhagavad Gita su श्रीमद् भगवत् गीता ओके Gita su Saraswati sa Gita su okay ओके मैम first shloka second pada पुनर्योगं च संससि Shamsasi Sham Shankara first one second pada first shloka second pada संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ first shloka not first shloka second pada okay yes third pada यश्रेय एते योरेकम् okay fourth pada तन्मे ब्रूहि सुनिश्चितम् तन्मे ब्रूहि ब्रूहि सुनिश्चितम्
ब्रूहि सुनिश्चितं सुनिश्चितं सु सुनिश्चितं. सुनिश्चितं Third shloka, first pada. ज्ञेयश्च नित्यसंन्यासी Fifth shloka, first pada. यत् साङ्ख्य प्राप्यते Yat sankhyaih prapyate sthanam. Yat sankhyaih prapyate sthanam. यत् साङ्ख्य प्राप्यते स्थानं प्राप्यते स्थानम् ओकेங்களா Sixth shloka, fourth pada. न चिरेणाति गच्छति Nachirenadhi. Nachi, not nachi. Nachi. इळिकाम सारी नचि नचिरेणादि गच्छति Eighth shloka, Bhagini. Pashyan shrunvan. Repeat. पश्यन् शृण्वन् Sprishan jigran. जिघ्रन् Ashnan gachan swapan shwasan. Okay, practice. ओके मैम Even ninth shloka also, first pada. Pralapan visrijan grinhan. गृह्णन् उन्मिषन् निमिषन् अपि Okay. 10th shloka, first pada. ब्रह्मन् यदाय कर्माणि Brahmanyadhaya karmani. Brahmanyadhaya karmani. ஆதாயம் படிக்கணுங்களா இங்க Brahmanyadhaya. Brahman, there Vitham. Brahman adhaya karmani. Karmani. ओ ब्रह्मन् याताय कर्मणि Karmani. कर्माणि Okay. 14th shloka, second pada. लोकस्य सृजति प्रभुः Prabhuhu. Okay. Fourth pada. स्वभावस्तु प्रवर्तते Swabhavastu pravartate. Swabhavastu. अस्तु Okay. ओके मैम 15th shloka, first pada. नातन्ते कश्चित् Nadatte. 1 minute. Bhagini. Nadatte. इत्ते नादत्ते नादत्ते कस्यचित् पापम् And 15th shloka, third pada also. Ajnanena vrutam jnanam. अज्ञानेनावृतं ज्ञानं Tena muhyanti jantavah. तेन मुच्यन्ति जन्तवः 16th shloka, first pada. Jnanena tu tadajnanam. ज्ञाने तज्ज्ञानं Tadajnanam. तदज्ञानं तदज्ञानं Yeshanashitam atmanah. येषां नाशिदमात्मनः देशामादित्यवज्ञानं But that's all. Practicing. Okay, ma'am. 17th shloka, first pada. तद्बुद्धयस्तदात्मानः Tadbuddhayas. Tadatmanah. तद्बुद्धयस्तदात्मानः दयास्पद Okay. Third pada. Gachyantya पुनरावृत्तिं Jnana nirdhuta kalmashaha. ओके मैम 18th shloka, second pada. ब्रह्मणे कविहस्तिनि Hastini. ब्रह्मणे कविहस्तिनि Brahmane. ब्राह्मणे कवि Hastini. हस्तिनि 19th shloka, third pada. दोषां समं ब्रह्म Bhagini, full all the shlokas have
mistakes. You have to practice little more. அப்படியே நான் கொஞ்சம் பதட்டத்திலே இது பண்ணிட்டேன் மேம். Okay, Bhagini, it will take time, but practice more. ఓకే మ్యామ్. ఓ మ్యామ్. Okay, ధన్యవాదాలు. ధన్యవాదాలు భగిని. Murali Mahodaya, you can start. हरिः ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संशसि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् गुपयोर्विन्दते फलम्। यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरभिकं गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाभागो दुःखमाप्तुमायोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्नन् गच्छन् स्वभन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्विषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मभद्रपत्रमिवाम्बसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यासस्यास्ते सुखौ वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतौ विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यति जन्तवः। ज्ञानेन तु ददज्ञानं येषां नाशितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानः तन्निष्ठस्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनि चैव स्वपाके च पण्डिताः समदर्शिनः।
इहैव दैर्जिजः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न ब्रह्मऋष्यत्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य च प्रियम् स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेत्वसक्तात्मा विन्दत्यात्मनि स यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं भवौ वेगं स युक्तः स सुखी नरः योऽन्धः सुखोऽन्धरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैता यतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगदेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारै यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तज्जदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। First shloka, second pada. पुनर्योगं च संससि Shamsasi. Sham. First sha is Shankarasha. Sham. पुनर्योगं च संससि. Okay. Fifth shloka, second pada. तद्योगैरभिगम्यते तद्योगैरभिगम्यते. Fourth pada. यः पश्यति स पश्यति. Yah pashyati sa. There is no dirgha Mahadev. Yah pashyati sa. Pashyati. यः पश्यति स पश्यति. No dirghas in there. Sixth shloka, second pada. दुःखमाप्तुमयो गतः. दुःखमाप्तुमयो गतः. Eighth shloka, fourth pada. अश्नन् गच्छन् स्वपन् स्वसन्. Swapan. Pan. स्वपन् स्वसन्. Shwasan. First shahid Shankarasha. Swasan. Shwasan. Okay. Swapan. I am hearing like a swaban. Ba I am hearing that is not ba pa. Swapan.
10th shloka, 3rd pada. Any? 10th shloka, 2nd pada. 3rd pada. 10th shloka, 3rd pada. 10th sloka. 3rd pada. Lipyatena sa papena. Lipyatena sa papena. There is no dirghas, Mahodaya. Nasa papena. Continue, Mahodaya. 4th pada also. Lipyatena sa papena. Patnapatra vimivambasa. 13th shloka, 2nd pada. Sanyasyaste sukhau vasi. Vashi. But Shankarasha, you have to practice, Mahodaya. Sanyasya, there is no dirghas. Sanyasyaste sukhau vashi. Sanyasyaste sukhau vashi. 14th shloka, 3rd pada. Na karma phala sayyogam. Swabhavastu pravartate. 15th shloka, 4th pada. Tena muhyanti jantavaha. 17th shloka, 2nd pada. Tannishtas tatparayana parayanaha. 18th shloka, 3rd pada. Shuni chaiva swapake cha. There you are missing Yuttu Mahodaya. Shuni chaivashvapa kecha. Chaivash. Oh. Shuni chaivash. Shuni chaiva swapake cha. Yes. And 19th shloka, 1st pada. Ihaiva daijidas sargaha. 22nd, 1st pada. Yehi samsparsha ja bhogaha. Bhogaha, Mahaprana, bhogaha. Yehi samsparshaja bhogaha. Samsparsha ja bhogaha. 25th, 2nd pada. Rushayah china kalmashaha. After visarga, ksha letter comes means it should be ha. Rushaya, full letter should come, not ha, not like that. Rushayah china kalmashaha. Rushayah. Rushayah china kalmashaha. Note it down, that one. Okay. 27th, 1st shloka. Sparshan kritva bahir bahyan. Bahir bahyan. No, Bahir bahyan. not bahir. Bahir. Bahir bahyan. Bahir bahyan. That's all. Dhanyavadaha. Little more practice.